हरि ओं। नमस्कारः। आरो सूर्य श्रोतॄणां स्वागतमस्ति। सर्वेभ्यः नमः। वयं श्री अरविन्दस्य दी मदर् इति आङ्ग्लपुस्तकस्य संस्कृत अनुवादं पश्यन्तः स्मः। अत्र गतसप्ताहे दुष्कर कार्य निर्वहणार्थं शक्तिद्वयस्य आवश्यकता अस्ति भवति इति वयं ज्ञातवन्तः। तत्रापि ते के इत्युक्ते तत्र अधस्तः अस्माकम् अन्तः उपरि उन्मीलनं कृत्वा तत्र काचित् अभीप्सा भवेत्। उपरितः तस्य प्रतिग्रहणं कृत्वा कार्यं कारयितुं भवेत् भगवत्कृपा इति द्वयोः आवश्यकता अस्ति इति। तत्र भगवत्कृपा कथं सम्पादनीया, कुत्र भगवत्कृपा सिद्ध्यति तत्र इति विषयेपि स्वल्परूपेण तदपि दृष्टवन्तः वयं। यतः तन्निमित्तम् असत्यम् अज्ञानं न भवेत् इति। तदेव इतोपि किञ्चित् अग्रे अद्य ज्ञातुं प्रयत्नं कुर्मः। सन्ति काश्चित् अपरिहार्याः अनन्याः च अवस्थाः सत्य ज्योतिषः अवतरणार्थं यासु एव परमा शक्तिः अवतरिष्यति। तत्र केचन नियमाः सन्ति, काश्चन अवस्थाः सन्ति, तत्रैव एषा कृपा अवतरति इति स्पष्टं वदन्ति। तत्र का इत्युक्ते अपि च इतोपि तासु ऊर्ध्वतः अवतरन्ति अधस्तः समुन्मीलन्ति च साक्षात् सर्वोच्च विज्ञानशक्तिः एव भौतिक प्रकृतिं विजित्य सफलतया तां सञ्चालयितुं तदीयबाधाः च निर्मूलयितुं प्रभवति। तत्र नियमाः सन्ति इत्यपि वदति। तदा एव उपरितः कृपा अवतरिष्यति इति। अधस्तः अस्माकमपि अभिप्सा स्वच्छं भवेत् इति। तत्र द्वयोः मेलनेन किं भवति इत्युक्ते भौतिकप्रकृतिं विजित्य, एतत् फिजिकल् इति वयं यत् वदामः तदपि अधिगम्य विजित्य सफलतया तां सञ्चालयितुं तदीयबाधाः च, तदर्थं ये बाधाः भवन्ति, अग्रे कार्यं साधयितुं ये बाधाः भवन्ति तानपि दूरं करिष्यति इत्यपि वदति। ताः अवस्थाः तावत् इमाः। कुत्र तथा भवति इत्युक्ते सत्यं समग्रं च समर्पणं, भागवतशक्तिं प्रति अनन्यम् आत्मोद्घाटनम्, अवतरणपरस्य सत्यस्य सततं सर्वात्मना च वरणं, मानसिक प्राणिक भौतिक स्तराणां याः शक्तयः मायिका आकृतयः च अद्यापि पार्थिव प्रकृतिं शासति, तासां तत्र असत्यस्य सततं सर्वात्मना च विवर्जनम्। भगवत्कृपां प्राप्तुं वयं किं कुर्मः, अस्माभिः किं करणीयम्,
अस्माकम् अन्तःस्थितिः का भवेत्, कीदृशी भवेत् इत्यादिकम् अत्र इतोपि सुस्पष्टं करोति। तत्र समर्पणं समग्रं भवेत्, तत् सत्यवत् भवेत्, सत्यं भवेत् इति। तत्र अपि च अनन्यम् आत्मा उद्घाटनम्, उन्मीलनमिति यद्यपि वयं पूर्वम् उक्तवन्तः तदेव। अपि च उपरितः यदागच्छति तत् सर्वात्मनं सम्पूर्णमनसा तस्य स्वीकरणं तत्र स्वीकर्तव्यं। तदा मानसिकप्राणिकभौतिकस्तराणां याः शक्तयः माया इति वयं वदामः किल, आकर्षणम्, ओके, तत्सर्वमपि तत्र अधिगम्य वयं यदि प्रयत्नं कुर्मः इत्युक्ते वस्तुतः पार्थिवप्रकृतिं शाश्वती तासाम् असत्यस्य सततं सर्वात्मना विवर्जनम्। तद् फिजिकल् बाडि उपरि यत्किमपि तथा भवति एव, तस्य विसर्जनम् इत्युक्ते तस्य तिरस्करणं तु करणीयमेव, अस्माकं परतया तद् भवेत्। अनिवार्यतया अपेक्षिताः च एताः अवस्थाः। यदा एताः अवस्थाः अस्मासु भवन्ति तदा एव वयं भगवत्कृपां प्राप्तुं शक्नुमः। समर्पणं सम्पूर्णं स्यात्, देहिनः सकलानि अङ्गप्रत्यङ्गानि च अधिकुर्यात् इति आवश्यकम्। तत्र प्रत्यङ्गम् इति किमर्थं वदन्ति इत्युक्ते किञ्चित् समर्पणम् अभवत् किञ्चित् न अभवत् इति न चलति। न खलु पर्याप्तमिदं यत् अन्तरात्मा प्रत्युत्तरं दद्यात्, ऊर्ध्वतरमनः च स्वीकुर्यात्, न चापि एतत् अन्तः प्राणः नतः स्यात्, अन्तरात् अन्नमयचेतना न प्रभावम् अनुभवेत्। यदि किञ्चित् समर्पणम् अभवत् किञ्चित् समर्पणं न अभवत् इत्युक्ते तत्र कार्यं न भवति। प्रत्युत इतोपि पुरुषस्य कस्मिन्नपि अङ्गे बाह्य अतिबाह्य अपि अङ्गे तत्र ईदृशं किमपि तत्त्वं न स्यात् यत् संकोचपूर्वकम् आत्मानं तत्र अवशेषयेत्। संशय व्यामोहानां छल छद्मानां च पृष्ठतः आत्मानं गोपयेत्, विद्रोहं प्रतिषेधं वा कुर्यात्। तत्र समर्पणं तत्र सम्पूर्णं भवेत्, किञ्चित् समर्पितं किञ्चित् न समर्पितम् इति न भवेत् इति वदन्ति। एतत् किम् इति अग्रे इतोपि स्पष्टं पश्यामः। अस्मिन् तावत् नियमान् वयं स्वल्परूपेण जानन्तः अग्रे गच्छामः। जयतु जयतु भारतं, जयतु जयतु संस्कृतम्।